नमो नमः। यदक्षरं मनाख्येय मानन्दमजमव्ययं श्रीमन्निवृत्तिनाथेति ख्यातं दैवतमाश्रये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। रामकृष्ण हरि। मम नाम विकास दगडूराम राउत अस्ति। अहं संतश्री तुकोबराय गुरुकुलस्य द्वितीयवर्षस्य छात्रः अस्मि। अहं संस्कृतभाषायाः महत्त्वम् इति विषयं स्वीकृत्य किञ्चित् यथामक्ति वक्तुम् इच्छामि। संतश्रेष्ठ श्री निवृत्तिनाथ महाराज जन्म सप्तशतकोत्तर सुवर्णमहोत्सवः तथा च श्री गुरुवर्य बाबा तेषाम् अमृतमय जीवनस्य अमृत महोत्सवः। तर्हि आदरणीय श्री पांडुरंगाप्पा गडकरी पाटील तथा च शिवनई ग्रामस्थाः अत्र तुकोबाराय वाटिकायां महोत्सवस्य आयोजनं कृतवन्तः। तर्हि अहं संस्कृतभाषायाः महत्त्वम् इति विषयं किञ्चित् यथामक्तुम् इच्छामि। यद्यपि मम संस्कृतभाषायाः ज्ञानं समुचितं नास्ति तथापि स्वकीयविचारान् प्रकटीकरोमि करोमि। अमृतं मधुरं सम्यक् संस्कृतं हि ततोऽधिकं देवभोग्यमिदं यस्मात् देवभाषेति कथ्यते। अस्मिन् संसारे अनेकानां भाषाणां प्रयोगः भवति। तासु सर्वासु भाषासु संस्कृतभाषा सर्वोत्तमा विद्यते। संस्कारयुक्ता दोषरहिता परिष्कृता भाषा एव संस्कृतभाषा कथ्यते। इयमेव भाषा देवभाषा अमरगिरा सुरभारती देववाणी सुरवाणी गिर्वाणवाणी अपि उच्यते। एभिः अपि अस्याः भाषायाः महत्त्वं परिवर्धते। व्याकरण संबंधी दोषरहिता व्यवस्थित क्रिया कारक समन्विता या भाषा सा संस्कृत भाषा कथ्यते। सम्प्रति अस्माकं देशे अनेकाः भाषाः प्रचलिताः सन्ति यथा हिंदी बंगाली मराठी गुजराती उड़िया आसामी प्रभृतयः। सर्वासां भाषाणां जननी संस्कृत भाषा एव अस्ति। संस्कृत भाषायाः एव एतासां भाषाणाम् उत्पत्तिः। अस्माकं भारतीयानां समस्तं साहित्यम् अपि संस्कृत भाषायामेव वर्तते। अस्माकं सर्वप्राचीनग्रन्थाः चत्वारो वेदाः उपवेदाः वेदांगानि दर्शनशास्त्राणि धर्मशास्त्रं पुराणानि उपपुराणानि काव्यं नाटकञ्च इत्यादि समग्रमपि विशालं ज्ञानविज्ञानवैभवं संस्कृतभाषायामेव निबद्धं वर्तते। बाह्य साहित्यातिरिक्त जैन धर्मस्य बौद्ध धर्मस्य च महत्वपूर्णग्रन्थाः संस्कृतभाषायामेव लिखिताः सन्ति। भारतस्य सम्पूर्ण इतिहासः संस्कृतभाषायामेव निबद्धो वर्तते। देवासुराणाम् आख्यानम् अवताराणां कथाः महापुरुषाणां चरित्राणि राजनैतिकः वृत्तान्ताः वंशोपवंशानां विस्तृतं वर्णनं भारतीयानां विदेशेषु गमनं स्वसंस्कृते प्रचारश्चेति सर्वमपि भारतीयमिति वृत्तं संस्कृतस्यैव रामायण महाभारत प्रभृतिषु ग्रन्थेषु समुल्लिखितं वर्तते। महर्षि वाल्मीकि विरचितस्य रामायणस्य द्वैपायन वेद व्यास विरचितस्य महाभारतस्य च लोकोत्तरं महत्त्वं वर्तते संसारे साहित्ये च। संस्कृतमृते भारतीय इति वृत्तपरिज्ञानाय नान्यः कोऽपि पन्थः विद्यते। एवं च भारतीयानां धर्मः संस्कृति सभ्यता इतिहासः सदाचारादि विषयाणां कला ज्ञानं रीतिः नीतिः किमपि ज्ञानं संस्कृतं विना नैव भवति। अनेनैव कारणेन भारतीय जनतायाः कृते संस्कृतशिक्षायाः महती आवश्यकता वर्तते। यतः भारतस्य प्राणभूते द्वे विद्यते संस्कृतं संस्कृतिश्च। अतः एव उक्तं भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इति। संस्कृतभाषा अतीव वैज्ञानिकी विद्यते। अद्यत्वे संगणकस्य युगः अस्ति। अस्मिन् युगे संगणकनामयन्त्रस्य महत्त्वं सुविदितमेव। वैज्ञानिकैश्च अस्य यन्त्रस्य कृते संस्कृतभाषायाः आनुकूल्यं सर्वथा उद्घोषितम्। अतः भविष्ये संगणकयन्त्रचालनाय अस्याः भाषायाः महत्त्वं निस्सन्दिग्धम् इति मन्यते। संस्कृत एका वैज्ञानिकी भाषा। अतः विज्ञानवत् अस्याम् अपि अंगानि उपलभ्यन्ते छात्रैः। अतः भाषायाः अस्याः आधुनिकयुगे सार्थकत्वम् असन्दिग्धम्। यस्य संस्कृतस्य ज्ञानं न भवति
यस्य संस्कृतस्य ज्ञानं न भवति तस्य भारतीयतायाः किमपि ज्ञानं नैव भविष्यति। भारतराष्ट्रस्य विभिन्न प्रदेशेषु सांस्कृतिकदृष्ट्या ऐक्यसंरक्षणाय संस्कृतस्य महती आवश्यकता वर्तते। भारतीय एकता साधकं संस्कृतं भारतीयत्व संपादकं संस्कृतं ज्ञानपुञ्ज प्रभा दर्शकं संस्कृतं सर्वदानंद संदोहदं संस्कृतम् इति उक्त्वा अहं विरमामि। रामकृष्ण हरी। मला वाटतं